ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். துன்பமில்லா வாழ்க்கைக்கு அஷ்டமியில் துர்க்கை வழிபாடு செய்வது அவசியம். இன்று வெள்ளிக்கிழமையுடன் கூடிய அஷ்டமி வழிபாடு மற்றும் பாராயணத்துக்கு கூடுதல் பலன் கொடுக்கும். ராகு காலத்தில் செய்யும் வழிபாட்டுக்கு பலன் பன்மடங்கு. இந்த நன்னாளில் நாம் நாராயண பட்டத்திரி அவர்கள் முக்கோலக்கா பகவதி மேல் இயற்றி ஸ்ரீபாத சப்ததி பாராயணம் செய்யலாம். இது சொல்வோர் கேட்போரது துயர் துடைக்கும், குழப்பங்கள் தீர்க்கும், அமைதி கொடுக்கும், வாழும் காலத்தில் சகல சுகங்கள் கொடுத்து மோட்சத்தையும் தரவல்லது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ நாராயண பட்டபாத விரச்சித ஸ்ரீபாத சப்ததிஹி தியானம். தக்ஷாத करपल्लवेल सदसिं दक्षोद्वगे शूलिने वामोद्वे फलकोज्ज्वलां कटितटन्यस्तान्य हस्ताम्बुजां शूलाग्राहतकासरासुरशिरो निष्ठां प्रहृष्टां सुरैः जुष्टामिष्टफलप्रदां भगवतीं मुक्तिस्थलस्तां भजे। दक्षादः करपल्लवेल सदसिं दक्षोद्वगे शूलिने वामोद्वे फलकोज्ज्वलां कटितटन्यस्तान्यहस्ताम्बुजां शूलाग्राहतकासरासुरशिरो निष्ठां प्रकृष्टां सुरैः जुष्टामिष्टफलप्रदां भगवतीं मुक्तिस्थलस्तां भजे। यत्संवाहनलोभिनः शशिकला चूडस्य हस्ताम्बुज स्पर्शेनापि च लोहितायति मुहुस्त्वत्पादपङ्केरुहं तेनैवोदरकासरासुरशिरशृङ्गाग्रसञ्चूर्णन प्राचण्ड्यं तदनुष्ठितं किल कथं मुक्तिस्थलस्ते शिवे। त्वत्पादं निजमस्तके घटयितुं लोकेनु के के जनाः किं किं नारचयन्ति दुश्चरतपश्चर्यासपर्यादिकं मन्ये धन्यतमन्तु देवि महिषं वैरस्तयैव त्वया यन्मूर्नि स्वयमेव पातकहरं पादाम्बुजं पातितं त्वत्पादाम्बुजमर्पितं क्वनु शिवे किन्नुत्रयी मस्तके नित्यं तत्त्वविचारदत्तमनसां चित्ताम्बुजाग्रेषु वा किं वा त्वत्प्रणयप्रकोपविनमन्मारारिमौलिस्थले किं प्रोत्कण्डितघोरसैरिभमहादैत्येन्द्रमूर्धान्तरे त्वत्पादाञ्चलरूपकल्पलतिका बालप्रवालद्वयम् एतावत् कलयन्ति जातु शिरसा नम्रेण कम्रोज्ज्वलम् तेषामेव हि देवि नन्दनवनक्रीडासु लभ्यं पदं स्वर्वल्ली तरुणप्रवालभरणं सेवानुरूपं फलं दावल्यं परिलाल्यते पुररिपोरङ्गेण तुङ्गश्रिया किञ्च श्यामलिमापि कोमलतरे भात्येव गात्रे हरेः तत्तादृक्पदवीं ममापि जनयेत्यस्तोकसेवारसात् आरुण्यं तव लीयते चरणयोः कारुण्यमूर्ते शिवे। आरुण्यं तदिदं त्वदीयपदयोराभाति तत्केचन प्राहुस्तुङ्गणितं बभारभरण क्लान्त्याखिलोपागतम् अन्ये माहिषमूर्धपेशमिलितं रक्तद्रवं मन्वते मन्ये हन्तु न तेषु सान्द्रमनुरागोद्गारमेवाणयोः प्राहुः पद्मसमाश्रयं शतधृतिं त्वत्पादपद्माश्रया दन्तस्त्वत्पदपद्मवी। पद्मैक्षणवशात् कृष्णोऽपि पद्मेक्षणा यत्पद्मार्चनमामनन्ति सुधियो दारिद्र्यविद्रावणम् मुक्तिक्षेत्रगते भवानि तदपि त्वत्पादपद्मार्चनम् पादन्ते सरसीरुहद्रुहमिमं यत्सेवते पद्मभूः नूनं तत्स्वनिवास पङ्कजवर श्रीलङ्गनाशङ्कया गोविन्दोऽपि च वारिराशिदुहितुर्वासाब्जबाधाभिया स्वस्यैवाग्रकरोद्गृहीतकमलत्राणाभिलाषेण वा सेवन्ते कुलसम्पदेन कमयाः शीतांशवस्त्वत्पदं तत्पाको ननु वीक्ष्यते हि नितराम् अन्येषु शीतांशुषु एको बालक एव मौलिमयि ते यातो ललाटात्मताम् अन्यो निर्मलगण्डमण्डलदशाम् अन्यौ तु धन्यौ गतौ घोरं पादसहस्रकं प्रकटयन्नाशाशुभासां पतेर्ध्वान्तं नो पुनरान्तरं शमयितुं शक्नोति शैलात्मजे त्वत्पादद्वितयेन कोमलतरेणानेन चेतस्पृशा जन्तूनां बहिरन्तरन्दतमसं कृन्तत्यनन्तं शिवे सूर्येन्वग्निसमीरणादिसकलस्वर्वासिनामुन्मदः सर्वाण्येव पदानि यो मतितवान् दुर्वारशौर्योष्मणा तं घोरं महिषासुरं निजपदे नैकेन संमृद्नति यत्त्वं प्रत्यकृतास्ततः किमपरं त्वद्वैभवं ब्रूमहि एकं वामतयैव दक्षिणतयै वान्यत्पदं देहिनां ख्यातं मुक्तिपुरादिवासिनि शिवे चित्रं त्वयि त्वेदृशम् आनम्रेषु जनेष्वभीष्टकरणि पादावुभौ दक्षिणाम् आनम्रे तु कृतागसि स्मर हरे वामाक्षि वामावुभौ आनम्रस्य पुरद्रुहः शिरसि ते पादाब्जपातः शिवे जीयाद्येन बभूव पङ्कजवती मौलिस्रवन्ती क्षणम् किञ्चोदञ्चितबालपल्लववती जाता जटावल्लरी लाक्षापातवशेन सान्ध्यसुषमा सान्द्रा च चान्द्री कला दृष्ट्वा रात्रिषु चन्द्रपादजनितां पातोरुकाणां व्यतां देवि त्वं करुणाकुलेव कुरुषे तद्वैरनिर्यातनं मानानम्रमहीशमौलिवलभि वासस्य शीतद्विषो नित्यं पङ्कजपादगातजनिता बाधा यदा दीयते सम्भ्रान्तिस्तव देवि सा विजयते मानवनम्रे शिवे त्वत्पादाम्बुरुह प्रहारमुदिते मन्दं समुत्तायिनी लाक्षारागरसारुणं निपतितं गङ्गापयःशीकरं दृष्ट्वा शोणितशङ्कया तरलिता कान्तं यदालम्बताः सा पादद्वितया गतिर्जयति ते यस्यां गिरीन्द्रात्मजे प्राचीनेन्दुयुतेन केन्दुदशके मौलिस्थली सङ्गते स्वस्यैकादशमूर्तिता समुचितान्येकादशैवोडुपा नाबिभ्राण इवा बभौ स भगवान् एकोऽपि रुद्रस्वयं किं वैरिञ्च करोटिकोटिनिहतं किं वा पणिग्रामणे निःश्वासानिलकेदि तन्विदमिति प्रेमार्द्रसल्लापिना। प्राणस्योपशमे करेण शनकैरामृद्नता शम्भुना भूयश्चुम्बितमम्बुजद्युतिपदं ध्यायामि माये तव। पूर्वं जह्नुसुता सकृन्मुररिपोः श्रीपादसंक्षालनात् पुण्यादीदृशवैभवा समभवत् गोविन्द वन्द्ये शिवे। सेयं सम्प्रति शम्भुमौलिनिलया मानप्रसङ्गानतौ नित्यं त्वच्चरणावसेचन भुवा पुण्येन कीदृग् भवेत्। पूर्वं व्याकरण प्रपञ्चन विदौ लब्ध्वाप्यनेकं पदं किं नो तृप्तिमगादगादिपसुते शेषः पणिग्रामणिः। आलीनः शशिमौलिमूर्धनि चिरं प्रेम प्रकोपानतौ लब्धुन्ते पदमेकमेव कुतुकि नित्यं यतो वर्तते। तिष्ठन्त्यां प्रणय प्रकोपवशतो बाष्पाकुलाक्ष्यां त्वयि श्रीकण्ठेन कदर्पण प्रतिफलत् रूपे पुरोवर्तिनि। पादाग्रे पतितोऽयमित्यभिहिते सख्या तवालोकनं लोलं पादतले विभाति सहसा सा कोपमाली मुखे। कान्तालोकनलज्जया विनमिते कान्ते मुकाम्बोरुहे यासौ भूतलपातुकानयनयोः शोभा तवा भासते। सा तावत्तरुणारुणाम्बुजयुग भ्रान्त्या त्वदङ्घ्रिद्वय प्रान्ते भाति मरन्दपाणकुतुक भ्रान्तेव भृङ्गावली। किं ब्रूमः कुटिलात्मकोऽपि कबरि भारस्त्वदीय शिवे केली विश्लति तस्तनोति यदयं त्वत्पादसंस्पर्शनं। तद्भूयः सुमनोगणादृतगुणस्त्वन्मौलि संलाल्यतां दत्ते चित्रमसौ त्वदङ्घ्रिभजना किं केन नो लभ्यते। रागद्वेषमुखा हि विभ्रमभरा नश्यन्ति विश्वेश्वरी त्वत्सङ्गादिति मुक्तिदेशनिलये मिथ्या जनैः कथ्यते। उद्यद्वेषमुदार विभ्रमभरं गात्रं ददत्या त्वया रागोऽपि ध्रियतेऽधिकं चरणयोः शोणाम्बुजच्छाययोः। देवि त्वत्पदसत्परागमनिशं मौलौ समाबिभ्रतां साधूनामपरागतैव भवतीत्याश्चर्यमास्तामिदं। पादस्तेन करप्रभावलसितो जागर्ति सोऽयं पुनः चित्रं नाम करप्रभावलसितो दुष्टासुरं पिष्टवान्। द्वत्वेन स्थितयोस्त्वदीयपदयो द्वैतं निरस्य स्फुटं कैवल्यप्रतिपादने कुशलता जातेति कोऽयं क्रमः। किं वा युक्तिभिरत्र मुक्तिकरता व्यक्तैव ते पादयोः मुक्ता एव हि विस्फुरन्ति विमलास्तत्सङ्गिनो मेनकाः। पादाग्रं तव कामदं सुरलता शाकाग्रमाचक्ष्महे जाता यत्र हि बालपल्लवरुचिस्वैरेव रागोदयैः। उत्सर्पन्नकमण्डली सुषमया पुष्पालिरुत्पादिता सञ्जातालिनि निश्च मञ्जुलतरैर्मञ्जीरशिञ्जारवैः। देवी मदीयं तव सन्नतेशमकुटस्वर्लोककल्लोलिनी कल्लोलाहतिभिर्विशेषविमला जीयान्नकश्रेणिका यद्दावल्यमवाप्तुमाप्तकुतुकास्तो ये तपस्यन्त्यमे दीनः पेनकनाशमौक्तिकगणा शङ्काशशङ्कामहे माने शम्भुशिरः प्रकारचरितं नैव त्वदिच्छा कृतं जाने देवि पदाब्जयोस्तु पुरजिन् मूर्ध्ना विरोधादिदं ये ते पादनकांशुबद्धकलहाकां शीतांशु मन्दाकिनी भोगीन्द्रा किल शङ्करस्य शिरसा शङ्कां विना रक्षिताः। देवि त्वच्चरणोज्ज्वलन्नखगृणि श्रेणीषु लीनो नमन्नाभाति स्फटिकाचलस्फुटतटी शायीव सायन्नटः हंसालीन इव स्वयं कमलभूः क्षीराब्धिशायीव च श्रीभर्ता मघवापि नाकसरिति स्नायन्निवालक्ष्यते डोला केलिविदौ हिमाचलशिलादेशे समभ्याहतात् पादाग्रातव यानि यावकरस प्रस्यन्दनान्याम्बिके तान्यभ्यागतशुम्भसङ्गरभवत् रक्ताम्बुविस्तारणा बिन्दुक्षेपणिबाणि नन्ददमरि वन्द्यानि वन्दामहे डोलाकेलिषु यं हिमालयं शिलालग्नं वने वासिनो भक्त्या योगिवरास्त्रिपुण्ड्रकलिते लिम्पन्ति पालान्तरे यं सिद्धप्रमदा समेत्य तिलकं कुर्वन्ति नत्वा मुहुः तं दाक्षायणि ते कदानुपदयो ईक्षेयलाक्षारसं देवि त्वं मुरवैरिणः प्रणमणे यत्किञ्चिदाकुञ्चय श्रीपादाम्बुजमन्यतास्य शिरसि त्वत्पादलाक्षाञ्चिते श्रीभूम्योरितरप्रणामकृतमित्यन्योन्यमाशङ्कया रोषव्याकुलयोश्चिरं स भगवान् जायेत पर्याकुलः। प्राहुद्वाहविदौ हिमाचलसदस्यष्मादिरोपाययन् न स्प्रक्ष्यामि वियद्दुनीमिति पुनः सत्यं विधातुं च यत् दैत्योत्क्षेपणसाहसे विरचिते संवाहनार्थं च यत् तत्पादग्रहणत्रयं विजयति शर्वेण शर्वाणि ते। शुम्भस्ते किल देवि रागकलके पादप्रकारोत्सवं लब्धुं काङ्क्षितवानुपायमिह खल्वज्ञो न विज्ञातवान्। यद्यायोस्यत घोरमाहिषवपुर्धारी स वैरी ततः प्रागानिष्यत मूर्ध्नि कोमलरुचा पादारविन्देन ते। आणम्रे गिरिशे पदप्रकरणे दत्ते भवत्यारुषा नाते किं महिषोऽहमित्यभिहिते देवेन तस्मिन् क्षणे। आलिष्वा कलितस्मितासु पुनरप्युद्दाम पुष्यदृश स्तन्मौलौ जयति द्वितीयमपि ते पादाब्जसन्ताडनम्। पादाग्रं तव सङ्गरश्रमवशादाक्षारिलाक्षारसं विन्यस्तं मृगणायकोपरि चिराजीयादगेन्द्रात्मजे। यत्कान्त्यैव च लोहितो मृगपतेर्दैत्यप्रकारोद्गलत् रक्ताम्बः कणिकावहन्नपि तथा नामानि वैमानिकैः। नैवालिम्पनिलिम्पमूर्धसुनवासिंहोपरित्यज्यतां मा चेदं महिषस्य मूर्निरभसात् आलिप्य लोलुप्। कुप्यताम्। पत्युर्मौळिनदी जले परमिदं संक्षालनीयं त्वयेत् आलिकेलिगिरो जयन्ति गिरिजै त्वत्पादलाक्षार्पणे। न त्वैव प्रथमं त्वदङ्घ्रिकमलं तौ पुष्पवन्तावुभौ त्रैलोक्यं महसाभिभूय चरतु व्योमान्तरप्रान्तरे। नाते तौ कथमन्यथा परिगलल्लाक्षारसक्षालितौ वीक्ष्येते वृषशोणिबिम्बमुदयारम्भे प्रियम्बावुकौ। त्रैलोक्यं वशयन्ति पापपटलिम् उच्चाटयन्त्युच्चकैर्विद्वेषं जनयन्त्यधर्मविषये प्रस्तम्भयन्त्यापदः। आकर्षन्त्यभिवाञ्छितानि महिषः स्वर्वैरिणो मारणाः चित्रं त्वत्पदसिद्धचूर्णनिवहाः षट्कर्मणां साधकाः। किं कल्पद्रुमपञ्चकं प्रणमतामाकाङ्क्षितापादने किं पञ्चायुधबाणपञ्चकमिदं मारारिसम्मोहने। सूक्ष्मं किञ्चन पञ्चभूतवपुषो विश्वस्य किं कारणं त्वत्पादाङ्गुलिपञ्चकात्मकमिदं किं भाति शम्भोः प्रिये। डोलाकेलिषु दूरदूरगमनि प्रेङ्केङ्गणा विभ्रमे मेदिन्यामणिपातितं जयति ते नाते पदाम्बोरुहम्। भक्त्या सन्नमतां त्वदाननगलद्गानामृतामूर्च्छया भूपृष्ठे चिरशायिनां दिविशदाम् आगट्टना साध्वसात्। मञ्जीरप्रसरन्मसारसुषमारूपाकलिन्दात्मजा स्वच्छायनकांशु सञ्चयमयि गङ्गा च सङ्गामुखा। शोणः पादरुचां च यश्च मिलितो येन त्वदग्रे ततो मज्जन्तीव नमन्ति तत्र मुनयः सर्वेऽपि शर्वाङ्गणे। मञ्जीरार्पितशक्रनीलशकलश्रीचञ्चलीकाञ्चितं राजद्रेणुविभूषितं परमहंसालिभिरासेवितं त्वत्पादाग्रसरोजमङ्गुलिदलच्छायाभिराभासुरं विश्वग्रोचिनकांशुजालपयसि स्वच्छे समुच्छोभते। मञ्जीरस्वणमञ्जुविष्किररवि तत्सङ्गिनीलोत्पल छायारूपतमूलवेन कमिषा दक्षिणतारागणे। सन्ध्यारागनिभस्वकान्तिपटले त्वत्पादमूलात्मक प्रत्यूषोपगमे हि देवि लभते लोकः प्रमोदोदयम्। विद्यामुक्तिरमावधूषु नितरां कामातुरामाणवाः तप्ता स्वर्णककान्तिचन्दनरसैरालिप्य गात्रं निजं त्वत्पादाब्जरुचिप्रवालनिचिते भूमितलेशे रते नित्यं देवि भवत्कृपा प्रियसखि विश्वासतः केवलं। मञ्जीरक्वणितैक्षिपन्निव मुहुः श्रीमन्नकांशुद्गमैः दैत्येन्द्रं प्रहसन्निवारुणरुचा ऋष्यन्निवास्मै भृशं। धीरायां त्वयि निर्विकारमनसि त्वत्पाद एव स्फुटं पुष्णन् वैरिविकारमेष महिष ध्वंसि परित्रायताम्। क्षिप्रं देवि शिरस्पदेन महिषं पिष्ट्वा तदोदः पदम् दित्सन्त्यां त्वयि कण्ठभञ्जनभिया कण्ठीरवि विद्रुते मेदिन्यामपि भीतिकम्पिततनौ प्रेमत्वराशालिना शर्वेणैव निजाङ्कसीम्नि निहितं पादद्वयन्ते जयेत्। पूर्वं देवि पदाम्बुजेन महिषप्रध्वंसनाभ्यासतः पश्चात् कुत्सितशुम्भदैत्यविजयोऽप्येवं कृतः किं त्वया। नो चेद्भाति कथं कुसुम्भविजयी पादाब्जदेशोऽयमिति आलापे गिरिशस्य तद्विजयति मन्दस्मितं देवि ते। बिभ्राणेन मनोज्ञयावकरसं मञ्जुध्वनन्नूपुर श्लेषालङ्कृतिशालिना नखमणि जातप्रसाद श्रिया एकेनैव पदेन देवि महिषध्वंसे महीयस्तरः श्लोकोऽयं रचितस्त्वयेति विबुधाः संश्लाघनं कुर्वते। त्वं शम्भोर्महिषी भवस्य गसुते तेनोपहासाय ते दैत्यो यां महिषी भवन्नुपगतः सोऽयं कथं क्षम्यते। इत्थं नूपुरनिस्वनैरिव वदन् पादस्त्वदीयोरुषा शस्त्रप्रग्रहणात् पुरैव महिषं पिष्णन् परित्रायताम्। देव्या पङ्कशयोद्य कोऽपि महिषच्छद्मामकान् कण्टकः पादेनाहत इत्युदूढहसितं सख्या समावेदिते। सद्यः कण्टकशालिना करतलेनासाद्य पादाम्बुजं गृह्णन्नार्तिविनोदनाय गिरिषु जीयात् प्रियस्ते शिवे। त्वत्पादाङ्गुलिपल्लवैरगसुते देवि स्वयं पञ्चत्वयिः पञ्चत्वं गमितो महासुर इति स्वात्मानुरूपं कृतम्। एतैरेव नतो जनस्त्रिदशतां नीतो महेशः पुनः लक्षत्वं गमितः प्रसूनधनुषो विस्मापनं तद्वयं ब्राह्मं मागवनं च वाहनमहो मन्दैर्गतैर्निन्दितं दावल्येन न कत्विषां विहसितो वाहोऽपि माहेश्वरः। इत्थं वाहनवैरितां भजति ते पादस्ततो मन्महे कात्यायन्यमुनान्यगानि महिष कार्तान्तवाह भ्रमात्। सीमन्तप्रकरे सुरेन्द्रसुदृशां सिन्दूररेखात्मना माणिक्यद्युतिसंज्ञयैव मकुटि कोटिषु दैत्यदृहां शम्भोर्मूर्नि जटागटारुणरुचिव्याजेन पादप्रभैः ऐकाते परिणाममेति करुणा मूर्ते गिरीन्द्रात्मजे। नो केशः परमाश्रयः सुमनसां पादाब्जरेणुश्च ते नो मन्दारसिता परं स्मितरुचिर्मञ्जीरयोश्च द्वयी नो बाहुः कलकं समेत्य जयति त्वद्यानलीलाप्यसौ नो शुम्भत्तरलाक्षमाणनमिदं पादाम्बुजं चाम्बिके। नाते तावकवाहसिंहचकितास्त्वत्पादमूलेन ता नूनं बभ्रमुरभ्रमुप्रियमुख दिक्कुम्बिवीराशिरं। नो चेदेश कथं तदुन्नतशिरः सिन्दूरसन्दोहजो रागस्ते चरणाम्बुजे परिणमन्नद्यापि विद्योतते। त्वत्पादोऽयमजाश्रितश्च रुचिरस्पर्शान्वितो योगिनाम् अन्तस्ताकृतिरोष्मबाक् च महिष प्रध्वंसन क्रमे एवं कल्वकिलाक्षरात्मकममुं शैलेन्द्रकन्ये कथं भाषन्ते नतवर्गबन्धुमपवर्गालम्बनं वा जनाः। उन्मेलन्नकमण्डली हिमकणः शोणप्रभागैरिकं बिभ्राणः परिशोभमानकटको भूयो वनैकाश्रयः। गायः सिद्धवधूनिषेविततलः पादस्त्वदीयः शिवे राजत्येष हिमाद्रिपादवदिदं युक्तं हिमाद्रे सुते। दिक्पालैर्दशभिः पृथक् पृथगयं त्वत्पादयोरर्पितो दृश्यो भक्त्यनुराग एव दशदा शोणाङ्गुलिश्रीमिषात्। पादाभ्यामपि तान् प्रति प्रकटिता नूनं प्रसादाङ्कुरा दृश्यन्ते नखकान्तिपङ्क्तिदशक व्याजेन शैलात्मजे। मेघानां कुलिशस्य च प्रतिहता दाराक्रमन्तां चिरं नो दृश्येन्मददानवारि विभवु नाकस्य नागस्य च। पुत्रोऽयं मम सैनिकाश ददतां नित्यं जयन्तः सुखं त्वत्पादाम्बुजपातिनः सुरपतिरित्थं जयन्त्यर्तनाः। आज्यासक्तकरैर्द्विजन्मभिरकं हूयेयनोदानवैः स्वाहारोचितमस्तु पार्श्वमणिशं तादृक् च हव्यं लभै। रक्षावाणिति भूतिमाणिति च मे शब्दप्रसिद्ध्या शिवेनोपेक्ष्योऽहमिति त्वदङ्घ्रिनमणि जीयासुरग्नेर्गिरः। त्वद्भक्तागमबुद्धिपूर्वलिखितं स्याचेक्षमेता शिवे कान्तस्ते मयि रोषवान् कुरु पुनस्तस्यार्द्रभावं शनैः। देवि त्वं महिषाभिहन्त्रिचकितं त्रायस्वमेवाहनं कालस्येति जयन्ति ते पदनतौ लोलस्य सम्प्रार्थनाः। धर्माचारपरोहमित्यवमतो रक्षोभिरेकान्वयैर्मह्यं देवि विनिन्दितादिशमधुर्जातिद्विषश्चामराः। दैवादित्युभयच्युतो विशरणो रक्षोकमित्यादयः त्वत्पादप्रणतौ जयन्ति निरृतेरत्याकुलाः प्रार्थनाः। मत्पुत्र्या मम वा मुकुन्द गृहता भाग्यं न संक्षीयतां माहं पायिषि कुम्भजेन मुनिना कल्पान्तसूर्येण वा। द्वेधा मे सुरवाहिनी दयितता साधु त्वया रक्ष्यतां त्वत्पादाम्बुजपातिनो जलपतेरित्थं जयन्त्यर्तनाः। विश्वप्राणमयी त्वमेव मम तु प्राहुर्जगत्प्राणतां सर्वस्यापि सदा गतिर्हि भवति मामेव माहुर्जनाः। लज्जापादकमीदृशं जननि नः किं कुर्महे पाहि माम् इत्येवं पवनस्य ते पदनतौ वाचो जयन्त्याकुलाः। शङ्कोल्लासिगलोज्ज्वले समकरे पद्मेन कुन्दस्मिते पादागाधृतकच्छपे मुखमहापद्मे मुकुन्दाश्रिते। इत्यस्मन्निधिगात्रिनीलनयनि चर्चा पाहि माम्। तं पादनति शिवे विजयति सख्युः कुबेरस्य ते। सन्नामेषु भवत्पदाम्बुजनकच्छायां जटासङ्गिनी गङ्गेत्यालि जना वदन्ति विततं मा भूर्मुदा कोपिनी। दृष्टिर्मय्ययिनीयतां परुषमप्येकं वचो दीयताम् ईशानस्य भवानि ते पवनतौ इत्थं जयन्त्यर्थनाः। नाभीतो भवमादितस्तव बलात् पश्चादभीतोऽस्म्यहं धैर्यक्षेण त्रिमुखी कृतोऽपि चतुरास्योऽहं तवैव स्तवैः। त्वं विश्वात्मतयोपजन्यन पुनः स्रष्टारमाख्याहि माम् इत्थं देवि जयन्ति ते पदनतौ वाणीपतेर्वाणयः। आशीरस्ति मुखे विडम्बयति मां भूयोऽपि चाशीस्पृहा भोगा सन्ति सहस्रदा पुनरहं भोगान् कथं प्रार्थये। शेषोऽहं स्पृहयाम्यशेषसुखमित्येतच्च कासास्पदं नाते चिन्तय सर्वमित्यहिपते त्वत्पादपातो जयेत्। पार्वत्याः पदमत्र दृश्यमिति वा पादे भवत्वेन वा साधुत्वा तदुपास्तये हिततया पद्यान्यमूने स्फुटम्। सैषा मुक्तिपुरी गिरीन्द्रतनया भक्तेन नारायणेन आबद्धा खलु सप्ततिर्दिशतु वः कल्याणहल्लोकलम्। पार्वत्याः पदमत्र दृश्यमिति वा पादे भवत्वेन वा साधुत्वा तदुपास्तये हिततया पद्यान्यमूने स्फुटम्। सैषा मुक्तिपुरी गिरीन्द्रतनया भक्तेन नारायणेन आबद्धा खलु सप्ततिर्दिशतु वः कल्याणहल्लोकलम्। कल्याणहल्लोकलम् कल्याणहल्लोकलम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणी नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि रक्ष रक्ष महेश्वरी रक्ष रक्ष महेश्वरी। श्रीदेवी जगदम्बार्पणमस्तु। ॐ शान्ति शान्ति शान्तिः।